वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धि अविसर्गं पडन्तं तद् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिम् इमं मन्त्रम् उदाहरेत् ॐ हरिर्विदद्यान् मम सर्परक्षां न्यस्तान् कृपद्मपतघेन्द्रपृष्ठे दरारिचर्मासि खगेषु चाप पाशान्तदानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर् यादो घनेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनोऽव्यात् त्रिविक्रमज्ञे वधु विश्वरूपः उर्गेष्वटव्याजिमुखादिषु प्रभुः आयान् नृसिंहो सुरयूतपारिः विमुञ्चतो यस्य महाट्टहासम् दिशो विनेतुर्न्यपतः सनत्कुमारो वतु कामधेवाद् धयशीर्षा मां पतिदेवहेलनात् हे वर्षिवर्यः पुरुषार्च अवताजनान्ताद् पलोघनात् कल्किकले कालमलात् प्रपातो धर्मावनायोरुकृतावतारः मामेषवो गदया प्रातरव्याद्